श्री महादेव कवचस्य ऋषि वसिष्ठः देवता श्री महादेव छन्दनुष्टुप बीजर ॐ शक्ति नमः शिवाय कीलकन्ध्रो अर्थे विनियोगः श्री महादेव उवाच मम कवचं प्रपद्येऽहं त्रिलोक्यस्य हिताय च येन रक्षितो लोकानां न भयमस्ति कुतश्चन गले रक्षतु मे शम्भुः कण्ठे च नीलकण्ठकः कर्णयो शूलपाणिश्च नेत्रे मे त्रिपुरान्तकः मुखं मे मृड रक्षतु नासिका नागहारकः जिह्वां मे वागीश रक्षेत् कपालं कालभैरवः भुजौ भुजङ्गभूषण हृदयं ऋषिकेश रक्षतः नाभिरक्षतु मल्लेशो लिङ्गं रक्षतु शङ्करः जानुनी गिरिशो रक्षेत् पादौ चन्द्रोपं प्रभः सर्वाङ्गं पार्वतीनाथो दिग्वासाः पातु सर्वतः यः पठेत् कवचं भक्त्या नित्यं शुद्ध